श्रीगुरुभ्यो नमः। ओं नमो भगवते वासुदेवाय। ओं श्रीकृष्णाय परब्रह्मणे नमः। अथ 300तमं दशकं वामनावतारवर्णनम्। शक्रेण संयतिहतोऽपि बलेर्महात्मा शुक्रेण जीवितधनुः क्रतुवर्धिदोष्मा विक्रान्तिमान् भयनिलीनसुरां त्रिलोकीं चक्रे वशे स तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशादधितिविषण्णा तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयोव्रताख्यं स्वाद्वादशाहमचरत् त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं साद्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमं तमभिवर्षिति पुष्पवर्षैः हर्षाकुले सुरकुले क्रतुतुर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः प्रतुभ्यां त्वं तत्क्षणे पटुतमं वटुरूपमाधाः तावत् प्रजापतिमुखैरुपनीयमौञ्ची दण्डाजिनाक्षवलयाधिभिरर्च्य मानः देदीप्यमानवपुरीशकृताग्निकार्यः त्वं प्रार्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भावि महिमोचितगौरवं प्राक् व्यावृण्वतेन धरणीं चलयन्नयासीः छत्रं परोष्मतिरणार्थमिवाददानः दण्डं च दानवजनेष्विव सन्निधातुम् तां नर्मदोत्तरतटे हयमेधशालाम् आसेदुषित्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनुसनत् कुमारः योगीनुकोऽयमिति शुक्रमुखैः शशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरपुलकावृताङ्गः भक्त्या समेत्य सुकृती परिपूज्य पादौ तत्तोयमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोऽनुतदिदं दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्वं विभो गुरुपरालय पालयेथाः नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।